देवीं वाचमजनिं तदेवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेषु मोक्षं दहाना हेमगवागस्मानविदुष्टदयितो ध्रुवन्ते राजा वरुणो ध्रुवन्तेव बृहस्पतिः ध्रुवञ्चन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभमुहूर्तोऽस्तु स्वस्ति न नमन्तु ॐ नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवै नमः पृथिव्यै सप्रदसभाम्ने गोपाय ये च सभ्याः सभासदाः तां प्रियावदत्तु सर्वमायुरुपासदां सर्वेभ्यो श्रीमहाजनेभ्यो नमो नमः ओम शेषे हे परिषत् भवत्पादमूले मया समर्पित इमां सौवर्णीम् अल्पेयमसि यत्किञ्चित् दक्षिणां ताम्बूलं च स्वीकृत्वा